येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। राजन्वान् सौराज्ये इति पर्यन्तं वयं ह्यः पठितवन्तः। राजन्वान् सौराज्ये इति अग्रिमं सूत्रं प्राणिस्थादातो लच् अन्यतरस्यां लच् प्रत्यय प्राणिस्थात् आतः लच् अन्यतरस्यां विकल्पेन लच् प्रत्यय विधायकं सूत्रं। लच् इति मत्वर्थीय प्रत्ययः, लच् इति मत्वर्थीय प्रत्ययः। तत्र प्राणिस्थात् आतः लच् अन्यतरस्याम् इति पदच्छेदः। तदस्य अस्ति अस्मिन् इति अनुवर्तते। तदस्य अस्ति अस्मिन् इति अनुवर्तते। आदन्तात् प्राणिस्थवाचिनः शब्दात् मत्वर्थे लच् वा स्यात् इति सूत्रार्थः। आदन्तात् आकारान्त शब्दः। आकारान्त आदन्तात् किं किमस्ति? आदन्तात् प्राणिस्थवाचिनः शब्दात् मत्वर्थे लच् स्यात् इत्यर्थः। तत्र एवमस्ति, प्राणिस्थवाची अर्थात् प्राणी में वर्तमान प्राणिषु अस्ति इति प्राणिस्थवाची अनन्तरं हाकारान्त प्रातिपदिकेभ्यः मत्वर्थे विकल्पेन लच् प्रत्ययः स्यात् इत्यर्थः। तत्र प्राणिवाचकानां विषये प्राणिनाम् अङ्गवाचकविषये एव एतद् भवति इत्यर्थः। यदा उदाहरणं चूडालः, चूडालः चूडावान् इति। चूडालः इत्युक्ते यस्य उत्तमा शिखा अस्ति सः चूडालः। चूडा इत्युक्ते शिखा, चूडाकर्म इत्युच्यते न। चूडा इति शिखा इति। चूडामणि, चूडामणि इति प्रयोगः अस्ति खलु। यदा सीतायाः चूडामणि हनुमान् स्वीकृत्य आगतवान् इति अस्ति खलु रामायणे, चूडामणि इति। तर्हि चूडा इत्युक्ते केशभारः, शिखा। चूडा इति शब्दः, चूडा इति चूडा शब्दात् विकल्पेन लच्, चूडा लच्। चूडा अस्य अस्ति इति चूडालः, चूडा अस्य अस्ति इति चूडालः। चूडाल, चूडाल वैकल्पिकमस्ति। तेन कारणेन तत्र यदा वैकल्पे लच् प्रत्ययाभावपक्षे तु मतुप् प्रत्ययः अपि भवति। तेन चूडा चूडावान् इति रूपमपि भवति। मतुप् प्रत्ययः भवति चेत् चूडा मत्, चूडमादुपदायार्मदो इति सूत्रेण मादुपदायश्च मदोरुवायवादिभ्यः इति सूत्रेण तत्र मकारस्य स्थाने वकारादेशः
आकारान्तशब्दः अस्ति खलु चूडा इति आकारान्तशब्दः आकारान्तः भवति चेत् तत्र चूडावान् इति रूपं भवति। प्राणिस्थाद् किम् इति प्रश्नः। तत्र प्राणिवाचकविषयः अस्ति चेत् प्राण्यङ्गविषयः अस्ति चेदेव लच् प्रत्ययः भवति, अन्यथा तु न भवति। यदा शिखा इति दीपशिखा, शिखावान् दीपः, दीपस्यापि यदा शिखा भवति तत्रापि शिखा इत्येव उच्यते। यदा दीपस्य ज्वाला या ज्वाला भवति तस्य शिखा इति उच्यते शिखा। तर्हि शिखावान् दीपः अस्ति, परन्तु तत्र किमस्ति, तत्र प्राणिवाचकत्वं नास्ति। प्राणिवाचकत्वं नास्ति इति कृत्वा तत्र किमस्ति, शिखावान् इत्येव भवति। तत्र शिखालः इति प्रयोगः न भवति। तदर्थमेव सूत्रे प्राणिस्थात् इति शब्दस्य प्रयोगः कृतः। आतः किमर्थम् इति, आतः आकारान्तशब्दादेव भवति अयं नियमः। यत्र अन्यशब्दः हस्तः इति शब्दः अस्ति तत्र न भवति। पश्यतु, हस्तवान् इत्येव भवति, हस्तलः इति प्रयोगः न भवति, हस्तलः इति प्रयोगः न भवति। कारणं तत्र किमस्ति, तत्र आकारान्तत्वं नास्ति। प्रत्युदाहरणानि एतानि सर्वाणि प्रत्युदाहरणानि। तत्र आतः इत्यस्य निवेशेन यत्र अकारान्त ह्रस्वाकारान्तशब्दाः भवन्ति तादृशप्राणिस्थ तस्मात् न भवति, तत्र हस्तवान् इत्येव रूपं भवति। प्राण्यङ्गादेव इति उक्तं, तत्र वार्तिकम् एकं वार्तिकं वदति, प्राणी तस्य अङ्गवाची शब्दादेव भवति। यदा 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 अङ्गं नास्ति परन्तु प्राणिषु वर्तते, यदा बुद्धिः अस्ति, मेधा अस्ति इत्यादि अस्ति, तद् अङ्गवाचक अङ्गत्वं नास्ति तस्य, तेन कारणेन तत्र तु न भवति। मेधालः इति प्रयोगः न भवति, मेधावान् इत्येव प्रयोगः भवति। कारणं तत्र नियमः कृतः अस्ति, प्राण्यङ्गादेव भवति इति। प्राण्यङ्गादेव अयं नियमः भवति, न तु कुतः बुद्ध्यादि शब्देभ्यः न भवति। बुद्धि मेधा इत्यादि शब्देभ्यः न भवति। मेधावान् इत्युक्ते बुद्धिमान् इत्यर्थः। तस्मात् तत्र नास्ति, मेधावान् इत्यत्र नास्ति। एवम् अस्ति। तत्र चकार लच् इत्यत्र चकारग्रहणं किमर्थम् इति, तत्र चकारग्रहणम् इति विषये स्वरविषये किञ्चित् उक्तमस्ति, अहं पश्यामि, तद् वयं स्किप् कुर्मः। तत्र प्रत्ययस्वरेणैव सिद्धे अन्तोदात्तत्वे चूडालो असि इत्यादौ स्वरितो वा अनुदात्ते पदादौ इति स्वरितबाधनार्थः चकारः इति तत्र कश्चन विषयः उक्तः अस्ति। चूडालः इत्यादि लच् प्रत्यये चकारस्य इत्सप्तकरणस्य लाभः कः इति प्रश्नः। जनरली चकारः भवति चेत् चितः इति सूत्रेण तत्र अन्तोदात्तत्वं भवति। चकार इत्सप्तकं भवति चेत् चितः इति सूत्रमस्ति, चितः इति स्वविधायकसूत्रं, तेन किं भवति, तत्र अन्तोदात्तत्वं भवति। अत्र तु चकाररहित ला, एतद् केवलं चकारः नास्ति चेदपि तदन्तोदात्तत्वं तु सम्भवः अस्ति। तदेव प्रत्ययस्वरेणैव सिद्धे अन्तोदात्तत्वे चूडालो असि इत्यादौ पुनः किमर्थं तत्र लच् मध्ये चकारग्रहणं कृतम् इति प्रश्नः। तस्मात् तस्य उत्तरम् उक्तं, तत्र किं भवति, स्वरितो वा अनुदात्ते पदादौ इति स्वरितबाधनार्थः चकारः इति। तद् स्वरप्रक्रियायां वयं पश्यामः, यदा कदाचित् पठामः तदा। इदानीं वयम् अग्रे गच्छामः।
सित्मादिभ्यश्च इति अग्रिमं सूत्रं सित्मादिभ्यश्च सिद्ध्मादिभ्यश्च इति गणः अस्ति सिद्ध्मादिगणः कश्चन सिद्ध्मः इति कश्चन रोगविशेषः अस्ति सिद्ध्मा इति रोगविशेषः कश्चन रोगप्रकारः सिद्मलः इति उच्यते तस्मिन् अर्थे अस्ति लच् वा स्यात् गणपाठे अस्ति सिद्मादिभ्यश्च सिद्मा गडु मणि नाभि बीज वीणा कृष्ण निष्पाव पांसु पार्श्व परशु हनु सक्तु मास इत्यादि बहवः शब्दाः तत्र सन्ति एते सर्वे तत्र शब्दाः सिद्मादिगणपठितशब्दाः एतेभ्यः शब्देभ्यः किं भवति एतेभ्यः शब्देभ्यः तदस्य अस्ति अस्मिन् इति अर्थे तदस्य अस्ति अस्मिन् अर्थे किं भवति कः प्रत्ययः विधीयते लच् विकल्पेन लच् प्रत्ययः विधीयते मत्वर्थीय लच् प्रत्ययः विकल्पेन विधीयते यदा पूर्वसूत्रे विहितं तद्वदेव सिद्मादिभ्यः च लच् इति अनुवर्तते अन्यतरस्याम् इति अनुवर्तते तदस्य अस्मिन् इति एतावत् अनुवर्तते लच् अन्यतरस्यां तदस्य अस्ति अस्मिन् इति पुनः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एते अधिकाराः लच् वा स्यात् इति तत्र मधुपपि भवति तत्र यदा मतुप प्रत्ययः अपि भवितुमर्हति तत्कारणेन लच् वैकल्पिकमस्ति खलु वैकल्पिकमस्ति इति कृत्वा लच् एतदपि भवति तदेव सित्मलः इत्यपि रूपं भवति अनन्तरं सित्मवान् इत्यपि रूपं भवति सित्मलः इत्यपि अस्ति सित्मवान् इत्यपि अस्ति सित्मलः सित्मवान् इति तर्हि तत्र कथं भवति सित्म कथं विग्रहवाक्यं कथं भवति सित्म अस्य अस्ति इति न सिद्मं नपुंसकलिङ्गमस्ति सिद्मम् अस्य अस्ति इत्यर्थे सिद्म शब्दात् सिस्म इति कश्चन कुष्ठरोगप्रकारः सिद्मम् अस्य अस्ति इति सिद्म शब्दात् ला भवति चेत् सिद्मल इति प्रयोगः भवति लच् भवति चेत् अन्यथा सिद्मवान् इति प्रयोगः भवति मतुप् सिद्ममत् स्मित् सिद्ममत् तदनन्तरम् अकारस्य वकारादेशः स्मित्मवत् स्मित्मवान् तर्हि एवं तस्य रूपमस्ति तदनन्तरं पुनः अग्रे पुनः किमस्ति तत्र कश्चन नियमः अन्यतरस्यां ग्रहणं मतुप् समुच्चयार्थम् इति अस्ति तेन सह अर्थात् समुच्चयेन सह भवति तत्र मतुप् समुच्चयार्थं न तु प्रत्ययविकल्पार्थम् इति प्रत्ययविकल्पः इति तथा नास्ति समुच्चयः अस्ति इति वदति अर्थात् लच्छपि भवति एतदपि भवति इति तेन अकारान्तेभ्यः इनिठनौ न तत्र किञ्चिदेकं विवरणम् अस्ति वस्तुतः एकनिमेषः
तस्य अकारान्त सित्मादि शब्देभ्यः इनि ठन् आदि प्रत्ययः न भवति इति आशयः। तत्र मतुप् प्रत्ययः भवति, मतुप् समुच्चयः भवति, अनन्तरं लच् अपि भवति। प्रत्ययविकल्पः नास्ति, मतुप् समुच्चयार्थः अस्ति इति उक्तं। तत्र एकनिमेषं मनोरमायां पश्यामः। अर्थात् ततश्च सित्मादिभ्यः लच् मतुप् च स्यात् इति लभ्यते। एकनिमेषः, अहमपि तावद् ह्यः न दृष्टवान्, तथापि पश्यामः। पूर्वसूत्रात् अन्यतरस्याम् इति अनुवृत्तं न लच् प्रत्यय विकल्पार्थं किन्तु मतुप् प्रत्यय समुच्चयार्थकमेव। मतुप् प्रत्ययः अपि भवति, उभयमपि भवति इति वैकल्पिकार्थः। वैकल्पार्थः अत्र नास्ति इति आशयः। अस्तु, ननु अन्यतरस्याम् इत्यस्य अत्र लच् प्रत्यय विकल्पार्थकत्वेपि तदभावे मतुप् सिद्ध इति वाच्यम्। किमर्थं यदा तत्र यदा लच् विकल्पं करोति चेदपि तस्य अभावे मतुप् प्रत्ययः तु भवति। लजभावे मतुवेव भवति, न तु अर्थः इनिठनौ इत्येतदर्थं समुच्चयविधानात्। अर्थात् अन्ये प्रत्ययाः न भवेयुः इति तदर्थमेव तत्र किं समुच्चयविधानम् इत्यर्थः। तेन सित्मादिषु ये आकारान्ताः तेभ्यः इनिठनौ न, अकारान्त शब्देभ्यः इनि तदनन्तरं ठन् इत्यादि पूर्वं वयं कृतवन्तः, दृष्टवन्तः। इनि ठन् इति प्रत्ययो न भवतः इत्यर्थः। केवलं मतुपेव भवति। एतत् सर्वं भाष्ये स्पष्टं। सित्म मणि विजय पांसु हनु पार्ष्णि इत्यादयः सित्मादिषु पठिताः। एवं च लच् वा स्यात् इति विवरणवाक्ये वा शब्दश्च अर्थे। अस्तु, तावदेव तत्र मतुपेव भवति, अन्य इनि ठन् इत्यादि प्रत्ययाः न भवन्ति इति तद् विशेषतया। एक गणसूत्रमस्ति, वात दन्त बल ललाटानाम् ऊङ् च इति एकं गणसूत्रम्। ऊङादेशः विधीयते। तत्र प्रकृतौ ऊङादेशः भवति। सित्मादिगणपठितशब्देभ्यः केचन शब्दाः सन्ति। ते वात दन्त बल ललाट एतेभ्यः शब्देभ्यः किं भवति? तत्र एतेभ्यः मतुपर्थस्य लच् प्रत्ययः भवति। प्रकृतौ वर्णस्य स्थाने तत्र ऊङ् आदेशः भवति। ऊङ् आदेशः अपि भवति। यस्य वातरोगः अस्ति इति चिन्तयतु। वातरोगी अस्ति कश्चन, तर्हि वातरोगी अस्ति चेत् तस्य नाम भवति वातूलः। वातूलः इति वदति। वातल वातल इति भवति, परन्तु अन्तिम प्रकृतेः अन्तिम स्थाने अन्तिम तत्र ऊङ् आदेशः भवति, ऊ भवति। तर्हि वात वातू इति भवति। वात वातू इति भवति। तर्हि वातल वातल वातल। तर्हि तकारस्य तकारोत्तर अकारस्य स्थाने ऊकारादेशः भवति। ऊकारादेशः भवति चेत् वातूलः इति प्रयोगः भवति। वातूलः। वातूल वातूल। वात एवं वातूलः दन्तूलः इत्यादि इत्यादि प्रयोगाः भवन्ति। वत्सांसाभ्यां कामबले इति अग्रिमं सूत्रम्। वत्सांसाभ्यां कामबले लच् इति अनुवर्तते, तदस्य अस्ति अस्मिन् इति अनुवर्तते। कामशब्दः बलशब्दः। वत्स अंस प्रातिपदिकेभ्यः कामार्थे बलार्थे च गम्यमाने विकल्पेन लच् प्रत्ययः भवति। वत्सलः
अंसलः इत्यादि प्रयोगाः भवन्ति। अर्थात् कामशब्दः बलशब्दः, एतद्द्वयमपि तद्वान् इति लाक्षणिकमस्ति अत्र। अर्थात् काम अस्य अस्ति इति अथवा बलम् अस्य अस्ति इति तद्वान् इत्यर्थे तत्र लाक्षणिकः शब्दः। तत्र कामवती बलवती च इत्यर्थः। कामवती बलवती च इत्यर्थः। काम इति स्नेहः इत्यर्थे अस्ति वस्तुतः। वत्सः अस्य अस्ति इति वत्सलः। यदा तत्र वत्सशब्दः प्रेम प्रेमभावः, स्नेहभावः, वात्सल्यं। वात्सल्यम् इति शब्दः अस्ति खलु, वत्सलं भावः, वत्सलः, वात्सल्यं। तद् वत्सलशब्दस्य निष्पत्ति नमस्ते सदा वत्सले, तर्हि वत्सलशब्दः। तर्हि वत्स इति शब्दः स्नेहः, प्रेम, काम इत्यर्थे वत्सशब्दः। तस्मात् तदस्य अस्ति इति वत्सलः, तदस्य अस्ति इति वत्सलः। वत्सः अस्य अस्ति इति वत्सलः। कनिष्ठेषु यः स्नेहं स्थापयति सः वत्सलः। पुनः अंसलः, अंस इति बलवान् इत्यर्थः। अंसौ अस्य स्तः इति अंसलः, बलवान् इत्यर्थः। बलवान् इत्यर्थः अंसलः। तस्मात् सूत्रार्थं पश्यतु। तत्र आभ्यां लच् स्यात् यथासंख्यं कामवती बलवती च अर्थे इति सूत्रार्थः। आभ्याम्, आभ्याम् इत्युक्ते वत्स अनन्तरम् अंस। आभ्यां लच् स्यात् यथासंख्यं कस्मिन् कस्मिन् अर्थे कामवती बलवती च अर्थे। कामवती तद्वान् इत्यर्थे। वत्सलः अंसलः इति रूपद्वयम्। फेनादिलच्छ, फेनादिलच्छ चाद्लच् चकारग्रहणात् फेनादिलच्छ अर्थात फेनात् इलच् च इति पदच्छेदः। फेनात् इलच् च। तत्र किं किमस्ति, इलच् इति एकः प्रत्ययः भवति, तदनन्तरं लच् अपि भवति चकारग्रहणात्। अन्यतरस्यां ग्रहणं मतुप् समुच्चयार्थम् अनुवर्तते, तर्हि मतुप् अपि भवति। वर्तमानकालिक सत्ताविशिष्ट फेन इति प्रातिपदिकं, फेन इति प्रातिपदिकात् किं किं भवति, इलच् प्रत्ययः भवति, चकारग्रहणेन लच् प्रत्ययः भवति, अन्यतरस्यां ग्रहणेन मतुप् प्रत्ययः अपि भवति। लच् अन्यतरस्यां तदस्य अस्त्यस्मिन् इति पदत्रयं तत्र विषयत्रयम् अनुवर्तते। लच् अन्यतरस्यां तदस्य अस्त्यस्मिन् इति। तेन रूपत्रयं भवति। फेनिलः इति लच्, लच् भवति चेत् फेनलः, मतुप् भवति चेत् फेनवान् इति। फेन शब्दः कस्मिन् तदस्ति खलु, फेनकं, फेनकम् इति वयं वदामः। किमर्थं फेनकम् इति वदामः, फेनमस्ति अस्ति इति। बुद्बुदः भवति, बुद्बुदाः भवन्ति खलु, तद् फेनमिति। किं तस्य तद्
भवन्तः किं वदन्ति मराठी भाषायां? फेस फेस फेस्। साबणाचं फेस वगैरे. आं सत्यं सत्यं। तर्हि फेन शब्दात् इलच् प्रत्ययः भवति। इलच् इलच् प्रत्ययः भवति फेन इल यस्य कारलोपे फेनिल इति शब्दः भवति। फेनिल। लच् प्रत्ययः भवति चेत् फेनल। तदनन्तरं मतुप् प्रत्ययः भवति चेत् फेनमत् फेनमत् माधुपदायोर्मधुर्वा एवादिभ्यः इति सूत्रेण तत्र किं भवति तत्र मकारस्य स्थाने वकारादेशः भवति। फेनवान् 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 किं कः कः ध्वनिः भवति? कस्य अस्ति ध्वनिः? प्रसाद्। रैट्, अग्रे गच्छामः। लोमादि पामादि पिच्छादिभ्यः शनेलचः इति अग्रिमं तद्वा? रैट्, तदेव अस्ति। रैट्, लोमादि पामादि पिच्छादिभ्यः शनेलचः इति अस्ति। लोमादिभ्यः शः, पामादिभ्यः नः, तदनन्तरं पुनः किमस्ति? पिच्छादिभ्यः किं भवति? इलच् इति प्रत्ययत्रयं, गणत्रयं, प्रत्ययत्रयं। लोमादिगणः, पामादिगणः, पिच्छादिगणः। लोमादिगणात् श, पामादिगणात् न, पिच्छादिगणात् इलच्। इति तत्र अनुवृत्ति अस्ति अन्यतरस्यां, तदस्य अस्त्यस्मिन् इति। लोमादिभ्यः शः इति प्रथमविषयः। लोमादिगणपठितशब्देभ्यः तदस्य अस्त्यस्मिन् इत्यर्थे किं भवति? लोमन्, रोमन्, बभ्रू, हरि, गिरि, कर्का, कपि, मुनि, तरु एतेभ्यः शब्देभ्यः श प्रत्ययः भवति। लोमशः इति प्रयोगः अन्यतरस्यामस्ति। लोमशः, लोमो रोमः समानं, रलयोरभेदः। लोमशः इति रोमवान् इत्यर्थः। रोमवान् पुरुषः। लोमशः, लोमवान्। तदेव पुनः रोमशः, रोमवान् इत्यपि अस्य अर्थे भेदः नास्ति, समानमस्ति। पुरुष रोमशः इति सामान्यतः पुरुषः इत्यर्थे स्तनकेशवती नारी लोमश पुरुषस्तथा इति तत्र स्त्रीपुरुष स्त्रीपुं लक्षणं लिङ्गानुशासने उक्तमस्ति। लोमश पुरुषस्तथा इति, लोमवान् इति। प्रक्रिया तु समानमेव अस्ति, तत्र किमपि नास्ति विशिष्टतया। लोमश लोपः तु षकारस्य न भवति, तद्धितमस्ति इति कृत्वा लोमवान्, रोमशः, रोमवान् इति भवति। पामादिगणपठितशब्देभ्यः चेत् न भवति। पाम इति रोगः अस्ति। पामः इति कश्चन रोगः। पामादिगणपठितशब्दः भवति। अन्येपि तत्र पामन्, वामन्, वेमन्, हेमन्, श्लेष्मन्, कद्रु, बलि, सामन्, उष्मन्, कृमि इत्यादि इत्यादि शब्दाः भवन्ति। तत्र तेभ्यः शब्देभ्यः किं भवति? तेभ्यः शब्देभ्यः न इति भवति। न। पामनः इति प्रयोगः। पामनः, पामनः, पामनः इत्युक्ते किं भवति? पामनः तत्र पामा अस्य अस्ति इति पामनः। पाम शब्दस्य किं वदति? तदस्ति खलु एकः ज़ोरियासिस् इति वदति इदानीन्तनकाले। ज़ोरियासिस् इति रोगः, यस्य कण्डूतिः भवति बहु, ज़ोरियासिस् इति। तस्य कृते आयुर्वेदे पाम
इति सः रोगः पामनः इति तेन कारणेन यस्य सा रोगपीडा अस्ति स पामनः पामा अस्य अस्ति इति पामनः तस्मिन् सन्दर्भे एक गणसूत्रम् अंगात् कल्याणे कल्याणार्थे अंगशब्दात् कल्याणार्थे न प्रत्ययः भवति तत्र सुंदर अंगयुक्त इत्यर्थः तेन कारणेनैव अंगना इति शब्दः भवति अंगना इत्युक्ते सुंदरी इत्यर्थः महिला अंगना अंगना शब्दस्य व्युत्पत्ति अंगशब्दः अंगशब्दात् न अंगानि अस्याः सन्ति अरे अंगानि तु सर्वासामपि सन्ति तर्हि कथं भवति अंगाः अस्याः सन्ति इति तत्र विशेषतया वक्तव्यं भवति सुंदर अंगानि इति करणीयानि भवन्ति तदर्थः स्वीकरणीयः लाक्षणिकं लक्षणया तथा अर्थः स्वीकरणीयः अन्यथा अंगानि सर्वेषां सन्ति एव तर्हि कथं भवति तर्हि अंगानि अस्याः सन्ति इति तत्र तस्मिन् अर्थे न प्रत्ययः इतोपि एकं गणसूत्रमस्ति लक्ष्म्या अच्छ लक्ष्मणः इति शब्दः पश्यतु कथं भवति ह्रस्वाकारः भवति तत्र लक्ष्मी शब्दात् न प्रत्ययः भवति न प्रत्ययस्य साहचर्येण ईकारस्य स्थाने ह्रस्व अकारः भवति लक्ष्मी इति शब्दः लक्ष्मी शब्दात् सौन्दर्ययुक्तः लक्ष्मीः अस्य अस्ति इत्यर्थे लक्ष्मणः इति लक्ष्मीः अस्य अस्ति इत्यर्थे सुंदरः इत्यर्थे लक्ष्मी इति शब्दात् न प्रत्ययः लक्ष्मी न तदनन्तरं लक्ष्मी शब्दस्य ईकारस्य स्थाने अकारादेशः तदेव लक्ष्म्या अच्छ इति उक्तम् अत् च ह्रस्वाकारः तर्हि ईकारस्य स्थाने ह्रस्वाकारः भवति तर्हि किं भवति लक्ष्म न नकारस्य नत्वे लक्ष्मण मूलशब्दः किमस्ति लक्ष्मी इति अस्ति खलु लक्ष्मी इति भवति तत्र ईकारस्य स्थाने अकारादेशः भवति तर्हि लक्ष्म न लक्ष्मण नकारस्य नत्वं लक्ष्मणः इति रूपम् विश्व इत्युत्तरपदलोपश्च अकृतसन्धेः इति इतोपि एकं गणसूत्रमस्ति विषुणः सन्धिकार्यात् पूर्वं किं भवति विश्वक् इत्युत्तरपदलोपः यदा विषु अंच न प्रत्ययः तर्हि तत्र अंच इति विश्वक् इति शब्दः अस्ति खलु विश्वक् विश्वक् इत्यत्र अंच अंचु उत्तरपदशब्दः अस्ति सः विश्वक् तर्हि तत्र किं भवति तस्य अंच इति भागस्य विश्वक् इति उत्तरपदलोपः अकृतसन्धेः पूर्वमेव यदा विषु अंच तस्मात् न प्रत्ययः भवति उत्तरपद अंच इत्यस्य लोपः भवति तर्हि विषु न विषुणः इति प्रयोगः भवति विषुणः इति विश्वं अस्य अस्ति इति विश्वं अस्य अस्ति इति
गणसूत्रमस्ति, वार्तिकमस्ति एतत्। तर्हि यदा भिन्नभिन्नप्रकारेण चलितुं शक्नोति इत्यादि तस्मिन् अर्थे विषुणः इति प्रयोगः। यदा कथमस्ति, यदा मुखं पृष्ठतः कृत्वापि गन्तुं शक्नोति अग्रे पुरतः, तादृशः अस्ति विषुणः। विषुणः इति तादृशप्रयोगः। अर्थात् मुखं पृष्ठतः कृत्वा पुरतः गन्तुं शक्नोति यः, तादृशः अस्ति विषुणः इति अस्ति। विषुणः इति तस्य प्रयोगः। एवमेव एकैकः प्रयोगः। अस्तु, पिच्छादिभ्यः इलच्, अग्रे गच्छामः। पिच्छादिभ्यः इलच् इति। पिच्छिलः, पिच्छवान्, उरसिलः, उरस्वान् इत्यादि प्रयोगाः भवन्ति। गणः अस्ति पिच्छा, उरस्, ध्रुवक, ध्रुवकः, जटा, घटा, कला, क्षेपे इति भिन्न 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 शब्दाः सन्ति। तत्र एतेभ्यः शब्देभ्यः पिच्छम् अस्य अस्ति इति पिच्छिलः। यः एवं पतति इत्याद्यर्थे यः यदा तत्र अस्ति किञ्चित् स्लिप्परि तादृशार्थे अस्ति सः प्रयोगः पिच्छिलः। पिच्छ शब्दादि इलच्, पिच्छिलः इति भवति। पिच्छवान् इत्यपि भवति, मतुप् भवति चेत् पिच्छवान्। एवमेवम् उरः अस्य अस्ति इति, उरः अस्य अस्ति इति, विशाल उरः वक्षस्थलं यस्य अस्ति इति सः उरस्। उरस् इति शब्दात् उरसिलः, उरस् इति शब्दात् इलच् भवति चेत् उरसिलः। उरस्वान् इत्यपि भवति, उरसिलः अपि रूपं भवति। यदि मतुप् भवति चेत् तत्र उरस्वान् इति मकारस्य वकारादेशः। एवं लोमादि पामादि पिच्छादिभ्यः शनेलचः इति सूत्रं तत्र समाप्तम्। प्रज्ञा श्रद्धा अर्चाभ्य नः इति अग्रिमं सूत्रम्। प्रज्ञा श्रद्धा अर्चाभ्यो नः। प्राज्ञः इत्यादि प्रयोगः एतेन भवति। प्राज्ञः इत्यादि प्रयोगाः भवन्ति। तत्र अन्यतरस्याम् इत्यानुवर्तते प्रज्ञा श्रद्धा अर्चाभ्यः नः इति पदच्छेदः। प्रज्ञा श्रद्धा अर्चाभ्यः नः इति पदच्छेदः। इदानीं भवन्तः अपि सूत्राणि दृष्ट्वा अवगन्तुं शक्नुवन्ति, कारणम् एतावान् अभ्यासः जातः। मेगा सीरियल् चलति। एषः अस्माकं महामहिं निरञ्जनः तु इदानीं पर्यन्तं शत एपिसोड् एडिट् कृत्वा स्थापितवान् अस्ति इति मन्ये। तर्हि मेगा सीरियल् अभवदेव। एतेन इदानीं वस्तुतः मया वक्तव्यमेव नास्ति, सूत्रं दृष्ट्वा भवद्भिरपि ज्ञातव्यम् इदानीम्। आम्, प्रज्ञा श्रद्धा अर्चाभ्यो नः। अस्तु, एतेभ्यः शब्देभ्यः न प्रत्ययः भवति। अस्तु, अन्यतरस्याम् इति अनुवर्तते तदस्य अस्त्यस्मिन् इति। परन्तु अस्माकम् एकः आनन्दः भवति, एकः स्पून् फीडिङ्ग् इति सर्वदा आनन्दः भवति। स्पून् फीडिङ्ग् इति सर्वदा आनन्दः। केवलं मुखम् उद्घाट्य उपविशामः, मुखे कोऽपि स्थापयति चेत् महान् आनन्दः भवति। इदानीम् एवं भवति। परन्तु मिलित्वा पठनमिति योग्यं। प्रज्ञा श्रद्धा अर्चा एतेभ्यः प्रातिपदिकेभ्यः मतुपर्थे न इति प्रत्ययः भवति। यदा प्राज्ञः व्याकरणम् इति तत्र अस्ति, पश्यतु। यः प्रज्ञा अस्मिन् अस्ति इत्यर्थे प्राज्ञः, प्रज्ञा अस्मिन् अस्ति इति प्राज्ञः। प्रज्ञा शब्दात् नकारस्य नकारलोपः भवति, अकारः अवशिष्यते।
आदिवृद्धि तर्हि प्राज्ञ इति भवति प्राज्ञः यदा वयं प्राज्ञां मते इत्यादिकं वयं वदामः खलु व्याकरणे यदा शास्त्रेषु प्राज्ञाः एवं वदन्ति प्राज्ञां मतम् एवम् अस्ति इत्यादि तदेव प्राज्ञो व्याकरणम् इति अर्थात् व्याकरणे प्राज्ञः प्रकृष्टं जानाति सः पुनः किमस्ति प्राज्ञा इत्यपि स्त्रीलिङ्गे प्राज्ञा इति स्त्रीलिङ्गे भवति प्राज्ञा इति भवति तत्र प्रज्ञा शब्दः प्रज्ञान शब्दस्य बोधकः भवति प्रज्ञानं ब्रह्म प्रज्ञा इति भवति श्राद्धः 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 श्रद्धा अस्य अस्ति इति श्रद्धा अस्य अस्ति इत्यर्थे श्राद्धः इति शब्दः श्राद्धः श्रद्धा शब्दात् न प्रत्ययः भवति नकारस्य अकारः श्रद्धा अ यस्य इति चेति अकारलोपः श्रद्धा अनन्तरम् आदिवृद्धि तर्हि श्राद्धः इति रूपं श्राद्धः तदनन्तरं पुनः अर्चा इति शब्दः भवति अर्चा अस्य अस्मिन् वा अस्ति इति आर्चः आर्चः निरञ्जनः अर्चः अस्ति भवान् पूजां करोति तर्हि भवान् अर्चः अस्ति तदेव पूजावाला अर्चाम् अर्चा अस्य अस्मिन् वा अस्ति इत्यर्थे अर्चा शब्दात् न प्रत्ययः भवति अकारः सर्वं समानं तदनन्तरम् आदिवृद्धि अन्त्यवर्णलोपः आर्चः इति वृत्तेश्च वृत्तिशब्दादपि वार्तिकं वृत्तिशब्दादपि न प्रत्ययः वार्तः इति प्रयोगः वार्तः वृत्तिः अस्य अस्ति इति वार्तः सः वार्तः अस्ति इत्युक्ते सः एम्प्लॉयी अस्ति वृत्ति अस्ति तस्य जीवनस्य किमपि तर्हि वार्तः अन्यथा अवार्तः भवति अन्यथा अवार्तः भवति वृत्ति नास्ति वृत्तिः अस्य अस्ति इत्यर्थे वृत्तिशब्दात् न प्रत्ययः आदिवृद्धि इकारलोपः वार्त सुप्रत्यय विसर्गे वार्तः इति प्रयोगः तपस्सहस्राभ्यां विनीनी इति अग्रिमं सूत्रम् तपस्सहस्राभ्यां विनीनी तपस्सहस्राभ्यां विनीनी तपस्सहस्राभ्यां विनीनी इति द्विपदं सूत्रं विनि इनि इति प्रत्ययद्वयं विधीयते विनि इति प्रत्ययः इनि इति प्रत्ययः प्रत्ययद्वयं तपस् सहस्र यथासंख्यं तपस् शब्दात् विनि प्रत्ययः सहस्र शब्दात् इनि प्रत्ययः विनिश्चेति द्वन्द्वः मत्वर्ते इति शेषः यथासंख्यमन्वयः विनि प्रत्यये इनि प्रत्यये च नकारादिकारौ उच्चारणार्थौ अर्थात् इकारः मध्ये विन् इति अवशिष्यते इन् इति अवशिष्यते तावदेव अस्ति तर्हि तत्र विनिन्योः इकारौ नकारपरित्राणार्थः अस्तु नाम तर्हि तपस्वी इति रूपं भवति तपस्वी पश्यतु तपः अस्य विद्यते
तपः अस्य विद्यते इत्यर्थे तपस्वी इति शब्दः। तपस् तपस् इति मूलशब्दः। तपस् इति मूलशब्दात् विनि प्रत्ययः, विनि प्रत्यये इकारः लुप्तः भवति, विन् इति अवशिष्यते। तपस्विन् तपस्विन्, प्रथम एकवचने तपस्वी, तपस्वी तपस्विनौ तपस्विनः। एवमेवं सहस्रम् अस्य अस्ति इति, यस्य हस्ते सहस्ररूप्यकाणि सन्ति, सहस्रकार्षापणम् अस्ति, यत्किमपि अस्ति सः सहस्रम् अस्य अस्ति इति सहस्रशब्दात् इनि प्रत्ययः, सहस्रशब्दात् इनि प्रत्ययः, सहस्र इन्, सहस्र इन्। सहस्र इन्। सहस्र इन् इति भवति चेत् किं भवति? सहस्रिन्, सहस्रिन् इति सहस्री इति रूपं भवति। तत्र सहस्रिन् इति रूपं भवति, सहस्री इति रूपं भवति। असन्तत्वात् अदन्तत्वात् च सिद्धे पुनर्वचनम् अनाबाधो मा बूधिति इति। सहस्रशब्दात् अदन्तलक्षण ठनः अपि बाधनार्थम् इह इन् विधानम् इति उक्तम्। अर्थात् अन्यथा ठन् प्रत्ययः भवितुम् अर्हति, अकारान्तत्वम् अस्ति खलु, सहस्र इति अकारान्तश, अत इनि ठनौ इति वयं पूर्वं पठितवन्तः न सूत्रं, तेन सूत्रेण तत्र ठन् भवितुम् अर्हति, तस्य बाधनार्थम् एतत् वस्तुतः किम् इन् विधानम् इति, एतत् समाधानं क्वचित् मूलपुस्तकेषु दृश्यते इति अस्ति। अस्तु, तलप्रयोजनमस्ति, सहस्राठ्ठनौ अपि बाधनार्थम्। अस्तु, तावदधिकं किमपि न, अग्रे गच्छामः। अञ्च इति सूत्रम्, अञ्च अण्णपि भवितुमर्हति, तपःशब्दात् सहस्रशब्दात् अण्णपि भवितुमर्हति, अञ्च। तपःसहस्राभ्यां मत्वर्थ इति शेषः। तपःसहस्राभ्यां मत्वर्थे अञ्च स्यात् इत्यर्थः, अण् प्रत्ययोऽपि भवितुमर्हति। तेन तपस्वी इत्यपि प्रयोगः अस्ति, तापसः इत्यपि प्रयोगः अस्ति। तपस्वी इत्यपि इव, तपस्वी इव तापसः इत्यपि प्रयोगः अस्ति। तत्र प्रश्नः अस्ति, तपःसहस्राभ्यां विनीन्यणः इति एकमेव सूत्रमस्तु, किमर्थम् अण् इति भिन्नं कृतम् इति एकस्मिन्नेव सूत्रे करोति। मनोरमाकारः वदति तपःसहस्राभ्यां विनीन्योर् यथासंख्यार्थं पृथक् सूत्रकरणम्, अन्यथा त्रयोऽपि प्रत्ययाः द्वाभ्यां स्युः इति वाच्यम्। तपःसहस्राभ्याम् इति तत्र एक विषयः अस्ति तत्रैव। पुनः अत्र योगविभागः, वस्तुतः योगविभागः उत्तरार्थमस्ति, अर्थात् तत्र वस्तुतः किमपि कारणं नास्ति। किं मूलतः वयम् एकं सूत्रमपि कर्तुं शक्नुमः, इनि भिन्न अनन्तरम् अण् इति एकं कर्तुं शक्यते, तत्र चिन्ता नास्ति। परन्तु किमर्थं योगविभागः कृतः, पुनः अण् इति विशिष्टं सूत्रं किमर्थं कृतम् इति चेत्, अण् इति विशिष्टं यत् कृतं तत् उत्तरार्थम् इति, योगविभागः उत्तरार्थः इति तत्र दत्तमस्ति। योगविभागः उत्तरार्थः इत्युक्ते उत्तरसूत्रे अण् इति तत्र अनुवर्तिनिमित्तं तद् वस्तुतः योगविभागः कृतः अत्र, अर्थात् भिन्नं भिन्नं कृतं, पूर्वम् एकः भागः अपरम् अन्यत् अनन्तरं तद् तथा ज्ञातव्यम्। अन्यथा एकसूत्रं कर्तुं शक्यमासीत्,
एकसूत्रेण तत् कार्यं सम्पादयितुं शक्यमासीत्, तथा आचार्येण तथा नाचरितं। विशेषतया अञ्च इति भिन्नं सूत्रमेव कृतं। तस्य आशयः तद् अग्रे योगविभागः अग्रे उत्तरार्थः अग्रिमसूत्रे सिकता शर्कराभ्यां च इत्यत्र तस्य अनुवृत्तिः भवति तदर्थम्। तर्हि अभवत् इदानीं प्रक्रिया। तपः अस्य अस्ति इत्यर्थे तपःशब्दात् अण् प्रत्ययः आदिवृद्धि तापस तापस तापसः एवमेव सहस्रः ज्योत्स्नादिभ्यः उपसंख्यानं तत्र ज्योत्स्ना इत्यादि शब्दाः भवन्ति तेभ्यः अण् प्रत्ययस्य उपसंख्यानं करणीयम् इत्यर्थः। ज्योत्स्नादिभ्यः उपसंख्यानम् इति वार्तिकम्। ज्योत्स्ना तमिस्रा कुण्डल कुतप विसर्प विपादिका इत्यादि शब्दाः भवन्ति ज्योत्स्नादि गणपठित शब्दाः। एतेभ्यः शब्देभ्यः अपि तदस्य अस्ति अस्मिन् इत्यर्थे किं भवति अण् प्रत्ययः भवति इत्यर्थः। ज्योत्स्नादि गणपठित शब्देभ्यः तदस्य अस्ति अस्मिन् इत्यर्थे अण् प्रत्ययः स्यादिति उपसंख्यानं करणीयम्। तर्हि ज्योत्स्ना इति शब्दः, ज्योत्स्ना इति शब्दात् तत्र अण् प्रत्ययः भवति ज्योत्स्नः इति रूपं भवति। ज्योत्स्नः इति ज्योत्स्नायुक्त रात्रि इत्यर्थः। तत्र शुक्लपक्षः इति ज्योत्स्नः इति शुक्लपक्षः। तामिस्रः इत्युक्ते कृष्णपक्षः। तमिस्रशब्दः, तमिस्रशब्दात् अण् प्रत्ययः भवति। तमिस्रा अण् कृष्णपक्षः इत्यर्थः। तामिस्रो नाम कृष्णपक्षः, ज्योत्स्नः नाम शुक्लपक्षः। सिकता शर्कराभ्यां च, सिकता शब्दात् शर्करा शब्दात् च अण् प्रत्ययः स्यात्। सिकता शर्कराभ्यां च, सिकता इत्युक्ते मृत्तिका। यदा यदा समुद्रतीरे सर्वं भवति सिकताः सन्ति अस्मिन् इत्यर्थे कः शब्दः भवति सैकतः इत्युक्ते सिकता अस्य अस्ति इति सैकतः घटः मृत्तिकया निर्मितः घटः सैकतः घटः। तर्हि सिकता सन्ति अस्मिन् इति सैकतः इति प्रयोगः। च इति चकारग्रहणम् अस्ति तत्र। अन्येपि उदाहरणानि भवन्ति तत्र। अस्तु, अनन्तरं पश्यामः। पुनः किमस्ति शर्करा। शर्करा शब्दात् किं भवति शार्करः इति रूपं भवति। शर्करा इति पाषाणखण्डाः भवति। शार्करः इति भवति। अस्तु, वयम् अत्र तिष्ठामः।